श्रीविष्णुचित्तकुलनन्दनकल्पवल्ली श्रीरङ्गराजहरिचन्दनयोगदृष्ट्यां साक्षात् क्षमां करुणया कमलादिपाण्यां गोदामनन्यशरणशरणं प्रपद्ये वैदेशिकश्रुतिकिरामविभूयसीनां वर्णेषु मातिनहिमानहिमाकृशां ते इत्थं वितन्तमभिमां सहसैव गोदे वर्णत्रिगोमुखरयन्ति गुणास्पदीयाः तत्रे यशस्सवनयोरमृतायमानां दुर्व्यां त्वदीयमणिनोपरसिन्दितानां गोदे त्वमेव जन्ये त्वदुष्टपारां वाचं प्रसन्नमबुधामह संविदेहि कृष्णान्वयेन हरिं यमुनानुभावं कीर्तयदावहाय सरस्वतीं ते गोदे विकस्वरधियां भवती कटाक्षां वाचस्फुरन्ति महानन्दमुचकवीनाम् अस्माकृशाममकृतौ जलदीक्षितानाम् अन्यायते दयते यदसौ मुकुन्दः तन्नीचितं नियमेस्तव मौलिकाम्ना तन्द्रेजायनि वैचैकिदानुभुम्बैः सोनाधरे विकुशयोरभितुङ्गभद्रा वाचां प्रवाहनिपहेति सरस्वतीं त्वम् अप्राकृतैरभिरसैव रचा स्वभावात् गोदाविदेवि कमितुर्ननुधर्मदासि वल्मे कतस्तवनदो वसुधात्मनस्ते चाजा बभूव समुनिकविसार्वभौमः गोदे किमद्भुतमिदं यदमीश्वरन्ते वक्रारविन्दनिवृन्दनिवा प्रबन्धाः गोतुं नवप्रियतमं भवदीय गोदे भक्तिं निजाग्रणे पावनीया गृणन्तः उच्चावचै विरहसङ्गवचैरुणन्तै शृङ्गारयन्ति हृदयं गुणवस्त्वदीयां मातः समुचितवतीमविष्णुदिक्तं विश्वोपजीवभूतं वसदा सुवाणां दावच्छिदं हिमर्षेर्यमूर्तिमन्यां सन्दभयोभितु हृदु सहजां विदुष्वां तातस्तुदेमिति पितस्तु जिलेशपस्यात् कर्णामृतैश्रुतिशतैरणवार्तपूर्वं तन्मौलिकन्दसुभगामप्रकृत्यमालां लेपे मकन्दरपदानुगुणं प्रसादं दिग्दक्षिणाभिपरिभक्तिमपुण्यलभ्यात् सर्वोदरा भवति देवि तवावतारात् यत्रैव रङ्गपदिना बहुमानपूर्वं निद्रालुनापि निखितं निखिता कटाक्षाः प्रायेण देवि भवदीयपदेशयोगात् गोदावरी जगहितं वयसा पुनीते यस्यां समेत्य समये श्रियं निवासा भागीरथी प्रभृतियो विभवन्ति पुण्या नागेशयस्तु न सुभक्षिरतः कलं ते जातस्वयंवरपदि पुरुषपुराणः एवं विलासमुचितं प्रणयं भवत्या सन्दर्शयन्ति परिहासगिरसखीनां वद्वद्यमाणसुरवीकृतचारुमौले हित्वान् बुधाङ्गरसिकाकलवैदयन्ति मध्युस्तवेश्वरिमितप्रतिकादलोलाः बर्हादपत्ररुचिमारथयन्ति भृङ्गाः आमोदपत्यति सदा हृदयङ्गमाभि साङ्गाविलाजलिताभि गुणोत्तराभि मौलिश्चतातव मुकुन्दकिरीटबाधा गोदे भवत्यधरिता कलवैदयन्ति गौमौलितामिनि विभोजरसाकृतीते सच्चन्दकल्पितसपदीः रसप्रमोदाः मञ्जुष्वनामदि दिवो विदधु स्वयन्ते स्वायम्वरं कमवियङ्करमूलदोषं विस्वार्यमानतरसा कमलेन दाभौ वक्षस्थले च कमलास्तनसन्दनेन आमोदितोऽभिघमै विविरङ्गिजुक्मे दत्ते नल्लेन शिरसा दौमौलितामा शूरापदेन बृहतयस्तमोत्तरीयम् आलापित्वदलकैरतिवाश्च प्रायेण रङ्गपतिरेश बिभर्ति गोदे सौभाग्यसम्भवदभिषेकमहाधिकारं तुङ्गैरकृतिमहिरस्वयमुक्तमाङ्गैः यं सर्वगन्धगिरिसादरमुद्वहन्ति आमोदमत्यमधिकश्च मालिकाभिः।